विषयः न्यायसूत्रविषयसङ्ग्रहः। प्रस्तुत प्राचार्यः सच्चिदानन्दमिश्रः वाराणसी। अस्मिन् व्याख्याने प्रतिपाद्यविषयाः एवं भवन्ति। प्रथमतः न्यायसूत्रपरिचयः, तत्र ग्रन्थकर्तृविषये गौतम अक्षपादरूप ग्रन्थकर्तृविषये विप्रतिपत्तिप्रतिपादनं, तदनन्तरं सूत्रे उद्देशलक्षणपरीक्षाः क्रमेण भवन्तीति, प्रथमाध्याये उद्देशः लक्षणञ्च तत्त्वानां विषये कृतं, द्वितीये अध्याये प्रमाणपरीक्षा प्रवर्तते इति निरूप्यते। तदनु तृतीयचतुर्थाध्याययोः प्रमेयपरीक्षा भवति, पञ्चमे परिशिष्टतत्त्वानां परिगणनञ्च इति निरूप्यते। अनन्तरं समग्रस्य शास्त्रस्य एककर्तृकत्वस्य पुष्टिः, शास्त्रोद्देश्यं निःश्रेयसाधिगमः इति च प्रतिपाद्यते। तदनु शास्त्रप्रक्रिया विव्रियते। संसारः मिथ्याज्ञानमूलः, तन्मिथ्याज्ञानापाये अपवर्गः इति च प्रतिपाद्यते। अनन्तरं प्रमेयेषु मिथ्याज्ञानप्रतिपादनं, तत्र दोषाः करणत्रयेण निषिद्धाचरणविषये तद्धाने विहिताचरणं तेन मिथ्याज्ञानापायः इति प्रतिपाद्यते। अनन्तरम् उभयविधकर्मणां हानात् प्रवृत्त्यपायः भवति, तेन अपवर्गः इति निरूप्यते। अनन्तरं षोडशतत्त्वानां संक्षिप्तविवरणं भवति। प्रमाणप्रभृतिनिर्णयपर्यन्तं पूर्वं प्रस्तूयते, अन्ते वादादिसप्तकविवरणं, तेषां कथम् अपवर्गोपयोगिता इति तत्प्रकारश्च निरूप्यते। रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताया पतये नमः। नमस्कारः, अहं सच्चिदानन्दमिश्रः। न्यायसूत्रस्य विषये किमपि वक्तव्यं परिचयात्मकं प्रस्तुतम्। अक्षपादेन गौतमेति अपरनाम्ना प्रसिद्धेन भगवता महर्षिणा न्यायसूत्रं प्रणीतम्। अत्र सन्ति 5 अध्यायाः। प्रत्येकम् अध्याये 2 आह्निके विद्यते। अयं ग्रन्थः, सम्पूर्णोऽयं ग्रन्थः एकेन अक्षपादेन प्रणीतः। अपरेण वा अत्रापि विदुषां विद्यते सन्देहः। तत्र सन्ति केचन विद्वांसः ये एवं स्वीकुर्वन्ति यत् प्रथमाध्यायात्मकं न्यायसूत्रम् एकेन प्रणीतं, द्वितीयाध्यायतः पञ्चमाध्यायपर्यन्तं न्यायसूत्रं केनचित् अपरेण विदुषा प्रणीतम्। तत्र विद्यते किमपि कारणमपि। यदि अस्य ग्रन्थस्य विषयाणाम् अवलोकनं क्रियते तदा एवं प्रतिभाति यत् येषां तत्त्वानां विवेचनं कर्तुं ग्रन्थकारः इच्छति तेषां सर्वेषामपि तत्त्वानां विवेचनं प्रथमाध्याये एव समाप्तिं गच्छति। तत्र हि प्रथमे एव सूत्रे ग्रन्थकृता एवं प्रतिपादितं प्रमाणप्रमेयसंशयप्रयोजनदृष्टान्तसिद्धान्त अवयव तर्कनिर्णयवादजल्पवितण्डा हेत्वाभासछलजातिनिग्रहस्थानानां तत्त्वज्ञानान्निःश्रेयसाधिगमः। पुनश्च एतेषां षोडशानामपि तत्त्वानां विवेचनं प्रथमे अध्याये एव परिसमाप्तिं गच्छति। प्रथमाध्यायस्य प्रथमे आह्निके केषाञ्चन पदार्थानां तत्
निर्णयपर्यन्तानां प्रमाणतः आरभ्य निर्णयपर्यन्तानां तत्त्वानां विवेचनं कृतमस्ति। द्वितीये आह्निके तु वादजल्पवितण्डा हेत्वाभास छलजातिनिग्रहस्थानानां विवेचनं कृतमस्ति। अतः प्रथमदृष्ट्या एवं प्रतिभाति यत् केवलं प्रथमाध्यायात्मकः एव ग्रन्थः केनचित् विदुषा गौतमेन अक्षपादेन वा लिखितः आसीत्। द्वितीयाध्यायतः आरभ्य पञ्चमाध्यायपर्यन्तः ग्रन्थः केनचित् अन्येन ऋषिणा लेखकेन वा प्रणीतः अत्रापि कश्चन प्रस्तावः विद्यते। अस्मिन् प्रस्तावे सन्ति केचन विद्वांसः यथा सतीश्चन्द्र विद्याभूषण प्रभृतयः येषाम् एवं चिन्तनमस्ति यत् समग्रं न्यायसूत्रं केनचित् एकेन विदुषा प्रतिपादितं लिखितं वा नास्ति। एकम् अपरमपि कारणम् अत्र प्रतीयते। नागार्जुनेन बौद्धविदुषा न्यायसूत्राणां खण्डनाय एकं ग्रन्थरत्नं प्रणीतमस्ति। वैदल्यसूत्र इति नामधेयम्। अस्मिन् वैदल्यसूत्रनामधेये ग्रन्थे श्रीमान् नागार्जुनः केवलं प्रथमाध्यायपर्यन्तमेव न्यायसूत्राणां परिगणनं कृत्वा चयनं कृत्वा तेषाम् एव सूत्राणाम् आनुपूर्वीशः एकैकशः खण्डनं विदधाति। तत्र ग्रन्थे नागार्जुनस्य प्रतिज्ञा विद्यते। तर्कज्ञानाभिमानेन वादं यः कर्तुमिच्छति तस्याहङ्कारहानाय वच्मि वैदल्यसूत्रकम्। अस्य अयम् अभिप्रायः। तर्कज्ञानस्य अभिमानं कृत्वा यः कश्चन वादं कर्तुं वाञ्छति तस्य अहङ्कारस्य विनाशाय परिशमनाय अहम् इमं ग्रन्थं करोमि। तर्हि यदि तेषां मन्तव्यमेवम् अस्ति, यदि सम्पूर्णं न्यायसूत्रम् एकेनैव विदुषा प्रणीतमस्ति तर्हि किं कारणं विद्यते यत् वैदल्यसूत्रकारः नागार्जुनः केवलं प्रथमस्यैव अध्यायस्य खण्डनं कर्तुं वाञ्छति। तस्य एतादृशी प्रतिज्ञा विद्यते। तर्कज्ञानाभिमानेन वादं यः कर्तुमिच्छति तस्याहङ्कारहानाय वच्मि वैदल्यसूत्रकम्। तर्हि सा प्रतिज्ञा तु तदानीमेव सफली भवितुमर्हति यदा तेन समग्रस्यैव न्यायसूत्रस्य खण्डनं विहितं भवेत्। किन्तु समग्रस्य ग्रन्थस्य खण्डनं तेन नैव प्रतिपादितम् अस्ति। अतः एषा आशंका जागर्ति यत् सम्भवतः न्यायसूत्रस्य प्रथमाध्याय एव प्रथमं प्रणीतः आसीत्। द्वितीयाध्यायतः आरभ्य पञ्चमाध्यायपर्यन्तः ग्रन्थः अनन्तरं केनचित् योजितः स्यात्। तत्र एषा समस्या एवं निर्धारयितुं शक्यते। कः परिपाटी विद्यते न्यायसूत्रे, कथं केन क्रमेण न्यायसूत्रे विषयाणां प्रतिपादनमस्ति, के विषयाः समग्रे न्यायसूत्रे प्रतिपादिताः सन्ति। यदि ते विषयाः विचारिताः, यदि वयं निश्चिनुमः यत् केषाञ्चित् विषयाणां क्रमशः प्रतिपादनं तस्मिन् ग्रन्थे विद्यते, तदा वयं निश्चयितुं शक्नुमः यत् समग्रो वा ग्रन्थः केनचित् एकेन विदुषा प्रणीतः किं वा
खण्डशः विद्वद्भ्यां लिखितः। तर्हि एवं अस्य ग्रन्थस्य विषये ज्ञातव्यम्। एका प्रक्रिया प्रतिपाद्यते अस्मिन् ग्रन्थे। सा प्रक्रिया सर्वथा नवीना, सर्वथा महत्वपूर्णा च विद्यते। एषा प्रक्रिया प्रायशः अनन्तरम् अन्ये बहुभिः विद्वद्भिः स्वीकृता ग्रन्थनिर्माणाय। सा प्रक्रिया च एवं विद्यते। उद्देशलक्षणक्रमेण परीक्षाक्रमेण ग्रन्थस्य निर्माणं करणीयम्। प्रथमम् उद्देशः स्यात्, अनन्तरं लक्षणं स्यात्, अनन्तरं च परीक्षा स्यात्। किं तावत् उद्देशपदार्थः, किं तावत् लक्षणं, का च परीक्षा। उद्देशविषये प्रोच्यते नाममात्रेण वस्तुसंकीर्तनम् उद्देशः। नामग्रहणपूर्वकं यत् विषयाणां परिचयः दीयते, नाम संकीर्तनं केवलं क्रियते, नामानि परिगण्यन्ते, तदुच्यते उद्देशः। अनन्तरं तावत् लक्षणं क्रियते। लक्षणं नाम असाधारणधर्मः। आङ्ग्लभाषायां डिफिनेशन् इति उच्यते। तर्हि न्यायसूत्रस्य या प्रक्रिया विद्यते तस्यां प्रथमं तावत् प्रथमसूत्रेण, किञ्च अनन्तरं तेषां प्रमाणानां, प्रमेयानाम्, अन्येषां च तत्त्वानां नामसंकीर्तनं विधाय लक्षणं क्रियते। एवं क्रमेण द्रष्टुं शक्यते यत् न्यायसूत्रस्य प्रथमे अध्याये उद्देशः विद्यते, नाममात्रेण वस्तुसंकीर्तनरूपः उद्देशः, अनन्तरं च तेषां तत्त्वानां लक्षणानि प्रतिपादितानि सन्ति। परीक्षा तु न कुत्रापि प्रथमेऽध्याये प्रवृत्ता। द्वितीयाध्यायतः आरभ्य परीक्षा क्रियते। प्रथमे अध्याये केवलं नाममात्रेण वस्तुसंकीर्तनं विधाय लक्षणानि प्रतिपादितानि। द्वितीये अध्याये, तृतीये अध्याये, चतुर्थे अध्याये च परीक्षा क्रियते। पंचमे अध्यायेपि परीक्षा विद्यते, किन्तु तत्रापि कश्चन क्रमः विद्यते। तत्रापि केषाञ्चन तत्त्वानां लक्षणानि अपि प्रतिपादितानि सन्ति। तर्हि द्वितीये अध्याये प्रमाणानां परीक्षा क्रियते। प्रथमेऽध्याये लक्षणानि विधाय, द्वितीये अध्याये प्रमाणानां परीक्षा क्रियते। 4 प्रमाणानि स्वीकृतानि सन्ति। प्रत्यक्षानुमानोपमान शब्दाः प्रमाणानि। प्रत्यक्षम्, अनुमानम्, उपमानं शब्दस्य। तर्हि द्वितीयेऽध्याये प्रमाणानां परीक्षा क्रियते, परन्तु तत्र कश्चन क्रमव्यत्यासोऽपि विद्यते। प्रमाणानां परीक्षा करणीया अस्ति चेत् प्रथमं प्रत्यक्षेण आरब्धव्यं, परन्तु प्रत्यक्षेण ग्रन्थकारः परीक्षां नैव प्रारम्भं करोति। किं करोति? प्रथमं संशयपरीक्षां करोति। संशयं परीक्षते। किं तावत् संशयं? कस्तावत् संशयः? संशयस्य किं लक्षणं? किं वा तल्लक्षणं सम्भवति न वा? एतत् सर्वं प्रथमं संशयविषये परीक्ष्यते। अनन्तरं प्रमाणसामान्यस्य परीक्षा क्रियते। प्रमाणसामान्यपरीक्षानन्तरं प्रमाणविशेषपरीक्षा अपि क्रियते। प्रत्यक्षस्य, अनुमानस्य, उपमानस्य, शब्दप्रमाणस्य च एवं क्रमेण परीक्षां विदधाति। अनन्तरं तावत् एतेभ्यः 4 प्रमाणेभ्यः अतिरिक्तानि कानिचन प्रमाणानि सन्ति न वा इत्यपि विचार्यते।
द्वितीये अध्याये। तत्र अर्थापत्तिः प्रमाणान्तरम् इति केचन स्वीकुर्वन्ति, अभावः प्रमाणान्तरम् इत्यपि केचन स्वीकुर्वन्ति, ऐतिह्यं प्रमाणम् इत्यपि केचन विद्वांसः स्वीकुर्वन्ति। एतत् सर्वं समुपस्थाप्य तेषां प्रमाणानाम् एतेषु चतुर्षु एव प्रमाणेषु अन्तर्भावः भवति, तेषां प्रमाणानाम् अतिरिक्तत्वेन स्वीकरणम् आवश्यकं नास्ति इति सर्वं सम्यक् प्रतिपादयति सूत्रकारः। पुनश्च तृतीये अध्याये प्रमेयाणां परीक्षां करोति। प्रमेय तत्र एवं कथयति न्यायभाष्यकारः, प्रमाणानि परीक्षितानि, प्रमेयाणि इदानीं परीक्ष्यन्ते। तर्हि आत्म शरीरेन्द्रियार्थ बुद्धि मनः प्रवृत्ति दोष प्रेत्यभाव फल दुःखापवर्गास्तु प्रमेयम् अनया रीत्या 12 प्रमेयं विद्यते इति न्यायसूत्रकाराणाम् आशयः। तेषाम् आत्मविषयेपि यल्लक्षणं प्रथमं कृतमस्ति तल्लक्षणविषये पुनश्च आत्मस्वरूपविषये अपि सन्देहः विद्यते। किम् आत्मा शरीरादिसङ्घातरूपः, किं वा शरीरमेव आत्मा, इन्द्रियमेव आत्मा, ज्ञानमेव वा आत्मा? अनया रीत्या भिन्नानि मतान्तराणि तत्र सन्ति। तेषां भिन्नानां मतान्तराणां समुपस्थापनपूर्वकं तेषाम् आलोचनं ग्रन्थकृत् करोति, तेषां समीक्षामपि करोति, पुनश्च प्रतिपादयति यत् आत्मा शरीरेन्द्रियादिभ्यः अतिरिक्तः नित्यश्च। पुनश्च तृतीयेऽध्याये चतुर्थेऽध्याये च प्रमेयाणां क्रमशः एकैकशः परीक्षां विधाय पञ्चमेऽध्याये तावत् केषाञ्चन परिशिष्टानां तत्त्वानां लक्षणं करोति। तत्र छल जाति निग्रहस्थानानाम् एवं रीत्या परिगणितानां तत्त्वानाम् अन्तिमं तत्त्वद्वयं भवति जाति निग्रहस्थानरूपम्। प्रथमेऽध्याये यदा ग्रन्थकृत् तत्त्वानां लक्षणानि करोति तत्र जातिविषये अत्यन्तं सूक्ष्मतया अत्यन्तं संक्षेपेण प्रतिपादयति, निग्रहस्थानविषयेपि अत्यन्तं संक्षेपेण प्रतिपादयति। अतः तेषां विभागः न कृत एव। पञ्चमाध्यायस्य प्रथमे आह्निके जातीनां प्रथमं विभागं करोति, विभागं विधाय च तेषां प्रत्येकं प्रतिज्ञाहानि प्रतिज्ञान्तर इत्यादि उत्कर्षापकर्ष वर्ण्यावर्णे विकल्प साध्य एवं रीत्या साधर्म्यसम वैधर्म्यसम अनया दिशा ज्यानि जात्युत्तराणि सन्ति तेषां जात्युत्तराणां समेषां 24 जात्युत्तराणि सन्ति, तेषां 24 जात्युत्तराणाम् एकैकशः विभागं विधाय तेषां सर्वेषामपि एकैकशः लक्षणानि प्रतिपादयति, उदाहरणमपि प्रतिपादयति। केन क्रमेण अनया रीत्या यदा जातीनां जात्युत्तराणां प्रत्यवस्थानं क्रियते पूर्वपक्षिणा तदा विरोधिना, तदा केन प्रकारेण तेषां जात्युत्तराणां समाधानं करणीयम् इत्यपि सर्वम् अस्मिन् पञ्चमाध्यायस्य प्रथमे आह्निके सूत्रकारः प्रतिपादयति। द्वितीये आह्निके तु निग्रहस्थानानां प्रतिपादनं करोति। द्वितीये स्थाने तु प्रतिज्ञाहानि प्रतिज्ञान्तरादीनां 22 निग्रहस्थानानां प्रतिपादनं तत्र करोति। सः प्रतिपादयति यत् एतानि तावत् निग्रहस्थानानि सन्ति। यदि कश्चन
अनया रीत्या वादे प्रतिज्ञां त्यजति अथवा स्वकीयां प्रतिज्ञां पालयितुम् असमर्थः भवति तदा सः निगृहीतो भवति। निगृहीतो नाम पराजितः भवति। अनया दिशा एतेषां सर्वेषां तत्त्वानां सामान्यक्रमेण संक्षेपक्रमेण के विषयाः सन्ति, केन क्रमेण एतेषां विषयाणां 5 अध्यायेषु प्रत्येकम् अध्याये 2 आह्निकयोः प्रतिपादनं ग्रन्थे अस्मिन् क्रियते इति प्रतिपाद्यते। यदि वयम् एतां पद्धतिं स्वीकुर्मः यथा च प्रतिपादितं, परम्परापि सर्वथा समग्रस्य न्यायसूत्रस्य एक एव लेखकः इति स्वीकरोति। सः कुत्रचिदपि एवं न कथयति यत् न्यायसूत्रस्य लेखकौ 2 विद्येते, कश्चन अतिरिक्तः वा लेखकः विद्येते, अपि तु एवमेव परम्परया सर्वथा स्वीकृतमस्ति। अक्षपादापरनाम गौतम एव समेषां न्यायसूत्राणाम् अस्य समग्रस्य ग्रन्थस्य लेखकः इति स्वीकृतमस्ति। पुनश्च एवं प्रतिभाति यदि समग्रस्य न्यायसूत्रस्य लेखकः एक एव, यदि समग्रं न्यायसूत्रं नागार्जुनस्य समक्षम् आसीत् तर्हि किं कारणं सः केवलं प्रथमाध्यायपर्यन्तमेव न्यायसूत्रं खण्डयति, अनन्तराणि न्यायसूत्राणि कस्माद्धेतोः तेन परित्यक्तानि। यतोहि यथा तस्य प्रतिज्ञा विद्यते तर्कज्ञानाभिमानेन वादं यः कर्तुमिच्छति, सा प्रतिज्ञा तु तदानीमेव सफली भवितुमर्हति यदा सः समग्रस्य न्यायसूत्रस्य आलोचनं करोति। परन्तु वस्तुतः यदि वयं पश्यामः नागार्जुनकृतान् अन्यान् ग्रन्थान् द्रक्ष्यामः तदा एवम् अस्माकं दृष्टिपथम् आयाति यत् वस्तुतः नागार्जुनस्य समक्षं समग्रं न्यायसूत्रम् आसीत्। किं कारणं तत्र? नागार्जुनस्य एकः अपरोपि ग्रन्थः भवति विग्रहव्यावर्तिनी। तस्यां विग्रहव्यावर्तिन्यां प्रमाणप्रमेयविचारविषये बहुधा चिन्ता कृता अस्ति। नैयायिकानां पक्षः विद्यते प्रमाणाधीना अर्थव्यवस्थितिः। तत्त्वचिन्तामणि कृता गङ्गेशोपाध्यायेन स्वकीये ग्रन्थे प्रमाणाधीना सर्वेषां व्यवस्थितिः इति प्रमाणतत्त्वम् अत्र विविच्यते इति लिखितमस्ति। सा तु स्वीकृतिः न केवलं नव्यन्याये विद्यते अपि तु प्राचीने न्यायेपि। अतएव यत्र षोडशानां तत्त्वानां परिगणनं कृतमस्ति तत्र प्रमाणानां प्राधान्यात् प्रमेयस्य प्रथमं प्रमेयपरिगणनात् प्राक् प्रमाणस्य परिगणनं कृतमस्ति, प्रमाणप्रमेय इति रीत्या। तत्र नागार्जुनेन विग्रहव्यावर्तिन्याः एका वृत्तिरपि लिखिता अस्ति। तस्यां वृत्तौ बहुषु स्थलेषु एवं वयं पश्यामः यत् न्यायसूत्रस्य प्रथमाध्यायातिरिक्तस्य भागस्यापि कुत्रचन आलोचना अनेकेषु स्थलेषु विहिता विद्यते। अतः एवं वयं निश्चिनुमः यत् समग्रमपि न्यायदर्शनं न्यायसूत्रम् एकस्यैव ग्रन्थकारस्य कृतिः विद्यते। तत्र अस्मिन् समग्रे न्यायसूत्रे के विषयाः केन क्रमेण प्रतिपादिताः सन्ति, अस्य ग्रन्थस्य किं तावत् उद्देश्यं विद्यते, अत्र वयम् एवं दृष्टिपथे
सर्वथा नयामः यत् उद्देश्यपदम् एतद्द्वयं भिन्नं भिन्नं पदमस्ति। उद्देशः मया प्रतिपादितः नाममात्रेण वस्तु संकीर्तनम्। उद्देश्यं तु प्रयोजनं भवति। केन प्रयोजनेन ग्रन्थकारः अस्य ग्रन्थस्य निर्माणं करोति, किं तावत् अस्य ग्रन्थस्य लक्ष्यं। तर्हि सर्वेषामपि दर्शनानां सामान्यतः एकमेव लक्ष्यं पुरस्तात् आयाति, तल्लक्ष्यं विद्यते निःश्रेयसाधिगमः मोक्षावाप्तिः समग्राणां दुःखानां विध्वंसः। अयमपि ग्रन्थः इदमपि दर्शनं तमेव लक्ष्यं तमेव उद्देश्यं मनसि निधाय प्रवर्तते। अतएव प्रथमे एव सूत्रे ग्रन्थकृता एवं प्रतिपादितं प्रमाण प्रमेय संशय प्रयोजन दृष्टांत सिद्धांत अवयव तर्क निर्णय वाद जल्प वितंडा हेत्वाभास छल जाति निग्रह स्थानानां तत्वज्ञानान् निःश्रेयसाधिगमः। तर्हि निःश्रेयसाधिगमः अस्य ग्रन्थस्य उद्देश्यं विद्यते। परन्तु आशंका भवति, किं निःश्रेयसाधिगमः ज्ञानेन त्वरितमेव भवति, ज्ञानानन्तरं किमपि अपरं वा करणीयं भवति, किं वा यदा ज्ञानं सञ्जातं तदानीमेव मोक्षस्य प्राप्तिः भवति, समेषां दुःखानां निवृत्तिः सञ्जायते। तर्हि नैयायिकाः एवं न स्वीकुर्वन्ति यत् ज्ञानात् परं त्वरितमेव समग्राणां दुःखानां निवृत्तिः भवितुमर्हति। किं तावत् तत्र एका प्रक्रिया प्रतिपादिता विद्यते। किं कारणम् अस्ति यस्मात् कारणात् वयम् अस्मिन् संसारे दुःखम् अनुभवामः। यदि किमपि कारणं तत्र विद्यते, यदि कश्चन आधारः तत्र विद्यते, तर्हि स आधारः चिन्तनीयः, तन्मूलं चिन्तितव्यं। यदि मूलं ज्ञातं चेत् तदा तस्य मूलस्य उच्छेदेन अस्य दुःखवृक्षस्य संसारस्यापि उच्छेदः कर्तुं शक्यते। यदि तन्मूलं ज्ञातं नास्ति तर्हि उच्छेदः कर्तुं न शक्यते। किं तन्मूलं? तत्र समाधीयते मिथ्या ज्ञानमेव तस्य मूलम्। किं तावत् मिथ्या ज्ञानं? मिथ्या ज्ञानं नाम तदभाववति तत्प्रकारकं ज्ञानं। यत् यथा नास्ति तत् तथा ज्ञायते, तर्हि तज्ज्ञानं मिथ्या ज्ञानम् उच्यते। यथा पुरो विद्यमानं किमपि वस्तु विद्यते, सा तद्वस्तु शुक्तिः, परन्तु तत्र ज्ञानं विद्यते इदं रजतम् इति। शुक्तिविषयकं यत् इदं रजतम् इति ज्ञानं, तज्ज्ञानं मिथ्या ज्ञानं। तथैव अस्माकं सन्ति विविधानि मिथ्याज्ञानानि। कानि तानि मिथ्याज्ञानानि? यत् आत्मा नास्ति तत्र आत्मा इति ज्ञानम्। अनात्मनि आत्मेति। यथा शरीरम् आत्मा नास्ति, इन्द्रियाणि आत्मा न सन्ति, परन्तु शरीरे एषा बुद्धिर्भवति, अहं गौरः। अहम् इति पदेन आत्मैव प्रतिभासितो भवति, परन्तु अहं गौरः इति उच्यमाने कस्य गौरता प्रतिभाति?
न आत्मनः शरीरातिरिक्तस्य किन्तु शरीरस्यैव गौरता प्रतिभाति। अहं स्थूलः इति ज्ञायमाने शरीरस्य स्थूलता न प्रतिभाति, परन्तु आत्मनः स्थूलता प्रतिभाति। स्थूलता विद्यते शरीरस्य, सा शरीरे विद्यमाना स्थूलता आत्मनि प्रतिभाति। यथा पूर्वोक्ते उदाहरणे रजतत्वं पुरो विद्यमानायां शुक्तौ नास्ति, परन्तु तस्यां शुक्तौ रजतत्वं प्रतिभाति। यद् रजतत्वम् अन्यत्र रजते विद्यते, तथैव यत् स्थूलत्वं यत् गौरत्वं शरीरे विद्यते, तत् स्थूलत्वं गौरत्वम् इत्यादिकम् आत्मनि आरोप्यते, ज्ञानं भवति अहं स्थूलः, अहं कृशः, अहं गौरः इति। तर्हि अनात्मनि आत्मा इति मिथ्या ज्ञानम्। तथैव यद् दुःखं विद्यते तस्मिन् दुःखे सुखमिति मिथ्या ज्ञानं भवति। यद् भययुक्तं विद्यते तस्मिन् भययुक्ते अभयमिति मिथ्या ज्ञानं भवति। अनया दिशा सर्वत्रापि स्थलेषु भिन्नेषु भिन्नेषु स्थलेषु यदात्मा न भवति तत्र आत्मेति ज्ञानं, यत् सुखं न भवति तत्र सुखमिति ज्ञानं, यत् दुःखं नास्ति तत्र दुःखमिति ज्ञानं। यथा अपवर्गे सर्वं विलीनं भवति, न सुखस्य लवलेशोऽपि तत्र विद्यते, अस्मात् कारणात् अयं भीष्मः अपवर्गः इति रीत्या तत्रापि मिथ्या ज्ञानं भवति। केचन वदन्त्यपि वरं वृन्दावने रणे श्रीगालत्वं भजाम्यहं, न तु वैशेषिकीं मुक्तिम् इच्छयामि जनार्दन। वृन्दावने अरण्ये श्रीगालत्वं भवेन्नाम, परन्तु वैशेषिक सम्मतां सुख विहीनां मुक्तिम् अहं न प्रार्थये। यतोहि इमम् अपवर्गं भीष्म इति स्वीकुर्वन्ति, भयप्रदम् इति भयप्रदोऽयम् इति स्वीकुर्वन्ति, एतादृशं मिथ्या ज्ञानं भवति। तर्हि भिन्नेषु भिन्नेषु मिथ्या ज्ञानं। यथा शरीर जन्म परम्परायाः विषये प्रेत्यभावः, केषां विषये मिथ्या ज्ञानं वस्तुतः सर्वेषां विषये मिथ्या ज्ञानं बन्धनप्रदं न भवति, परन्तु केवलम् आत्म शरीरेन्द्रियार्थ बुद्धि मनः प्रेत्यभाव फल दुःखापवर्गास्तु प्रमेयम्। अनया रीत्या प्रमेय वर्गे परिगणितानि ये तत्वानि सन्ति, तेषु विषये यन्मिथ्या ज्ञानं भवति तन्मिथ्या ज्ञानमेव बन्धनप्रदं भवति। अतएव तद्विषये एव तेषां प्रमेयाणां विषये एव मिथ्या ज्ञानं दूरीकरणीयम्। आत्मविषये यद् मिथ्या ज्ञानं, शरीरमात्मा, इंद्रियाणि आत्मा, मन आत्मा, ज्ञानमेव आत्मा, शरीर इंद्रिय बुद्धि वेदनादि दीनां संघात एव आत्मपदवाच्यः इत्यादीनि विभिन्नानि मिथ्या ज्ञानानि भवन्ति। तेषां सर्वेषां मिथ्या ज्ञानानां दूरीकरणम् अपेक्षितम्। अनेव दिशा शरीरादीनां विषयेपि, इन्द्रियादीनां विषयेपि, प्रेत्यभाव विषयेपि, यतो हि अनादिः शान्तः प्रेत्यभावः वस्तुतः। अयं प्रेत्यभावः मरणानन्तरं जन्म, मरणानन्तरं यत् जन्म भवति तदेव उच्यते प्रेत्यभावः। यतो हि प्रेत्य नाम इणगतो इति धातुः, प्र उपसर्गः। प्रेत्य इतः गत्वा अर्थात् मरणं, भावः नाम भमनं भावः, उत्पत्तिः भावः। मरणानन्तरम् उत्पत्तिरेव प्रेत्यभाव पदेन उच्यते।
तर्हि प्रेत्यभाव विषये अनादिः शान्तः प्रेत्यभावः इति वस्तुरीतिः इति तत्त्वव्यवस्थितिः। परन्तु तस्मिन् विषयेपि विविधानि मिथ्याज्ञानानि भवन्ति। सादिरयं प्रेत्यभावः अर्थात् उत्पादानन्तरं यदा मरणं भवति, मरणानन्तरं पुनः जन्म न भवति। यः कश्चन मृता यथा चार्वाकदर्शनेन प्रतिपाद्यते, अस्माकं यत् जन्म भवति, जन्मतः आरभ्य मरणपर्यन्तमेव जीवनं, ततः अनन्तरं किमपि नास्ति। तर्हि प्रेत्यभावविषयेपि भिन्नानि मिथ्याज्ञानानि भवितुमर्हन्ति। तथैव च अपवर्गविषयेपि अपवर्गोऽपि भीष्मोऽयम् अपवर्गः कः इमम् अपवर्गं वाञ्छेत। यतो हि बहु भद्रकं लुप्तं भवति, बहु कल्याणं लुप्तं भवति, बहु सुखं लुप्तं भवति। तस्याम् अवस्थायां किमपि सुखं न अनुभूयते। तर्हि किमर्थं कश्चन बुद्धिमान् तम् अपवर्गं प्राप्तुं प्रयतेत। अतः एतानि सर्वाणि मिथ्याज्ञानानि भवन्ति। मिथ्याज्ञानेन किं भवति? मिथ्याज्ञानेन दोषाः भवन्ति। के दोषाः? रागद्वेषमोहाः। मिथ्याज्ञानेन यत् अभययुक्तमस्ति तत्र रागः भवति, यद् वस्तुतः सुखयुक्तमस्ति तत्र द्वेषः भवति। यतो हि मोक्षावस्था अपवर्गावस्था सर्वथा अभीप्सिता, परन्तु तत्रापि द्वेषः भवति। यतो हि सर्वमपि सुखं तत्र विलीनं भवति, किमपि सुखं तत्र न अनुभूयते। अस्मात् कारणात् तया अवस्थयापि द्वेषो भवति। ताम् अवस्थां परिहर्तुं परित्यक्तुं जनाः वाञ्छन्ति। पुनश्च यत् त्याज्यं तत्र रागः भवति, तत्र अपेक्षा भवति इदं प्राप्तं स्यात्। अतः दोषैः प्रयुक्तः सन् यदा दोषाः सन्ति तर्हि दोषैः सह दोषैः प्रवर्तमानः जनः हिंसां करोति, स्तेयं करोति, प्रतिषिद्धमैथुनानि आचरति शरीरेण, पुनश्च वाचा अनृतभाषणं करोति, परुषभाष कठोरवचनानि प्रयुञ्जते, पिशुनं वदति, सूचनं करोति, मनसा परद्रोहं करोति, परिशां द्रोहं करोति, परद्रव्यस्य इच्छां करोति, नास्तिक्यं च आचरति। पुनश्च एतैः दोषैः प्रयुक्तः सन् एतानि एवं विधानि आचरणानि करोति। तर्हि यदा मिथ्याज्ञानम् अपैति, मिथ्याज्ञानापाये एवं आचरणं न विदधाति। यदा सः जानाति अहं न शरीरः, अहं शरीरातिरिक्तः, अहं शरीरस्य अधिष्ठाता, अहं शरीरस्य स्वामी, शरीरं तु केवलं मदीयं भोगायतनं विद्यते, केवलं भोगार्थं। कस्य भोगार्थं? यन्मया उचितम् अनुचितं वा आचरितं, यश्च धर्मः अधर्मो वा आचरितः, तस्य धर्मस्य अधर्मस्य वा यत् फलं भवति, यानि फलानि भवन्ति, तेषां सर्वेषां फलानाम् उपभोगार्थमेव इदं शरीरं विद्यते। अनया धारणया किं भवति? तेषां फलानाम् उपभोगे अस्माकं कश्चन दृढः रागो न भवति। यतो हि एतत् सर्वं तु मम कर्मानुसारं प्राप्तमस्ति।
अतएव अस्माकं या प्रवृत्तिः भवति सा अशुभा प्रवृत्तिर्न भवति, शुभा प्रवृत्तिर्भवति। शुभा प्रवृत्तिः का शरीरेण दानं करोति, अन्येषां परिरक्षणं करोति, अन्येषां सेवां करोति, वाचा सत्यं वदति, प्रियं वदति, स्वाध्यायं करोति, मनसा दयां करोति, अस्पृहां परद्रव्याभीप्सां न करोति, अस्पृहां करोति, श्रद्धां च करोति। पुनश्च धर्माधर्मौ धर्माधर्मौ द्वावपि प्रवृत्ति साधनौ विद्यते। धर्मेण अपि प्रवृत्तिः भवति, अधर्मेण अपि प्रवृत्तिः भवति। पुनश्च जन्म विषये जन्म किं भवति तत्र क्रमः एवं प्रतिपादितः। दुःख जन्म प्रवृत्ति दोष मिथ्या ज्ञानानाम् उत्तरोत्तरापाये तदनन्तरापायात् अपवर्गः। यदा तत्त्वज्ञानात् मिथ्या ज्ञानम् अपैति तदा मिथ्या ज्ञानापाये दोषाः अपयन्ति। किं भवति? दोषाः प्रतिपादिताः रागद्वेषमोहाः। यदा सद्विषयको रागो भवति सोऽपि दोषः, असद्विषयकः रागोऽपि दोषः। अतएव शुभ विषयकोऽपि रागः दोष एव, अशुभ विषयकोऽपि रागः द्वेष एव, दोष एव। तर्हि दोषः परिहर्तव्यः। एवं यदा ज्ञायते यत् किंचिदपि आचरणं मया विधीयते तस्य आचरणस्य फलं लप्स्यते। शुभ कर्म क्रियते चेत् तदापि, अशुभ कर्म आचरितं तदानीमपि, द्वयोरपि कर्मणोः फलं तु लप्स्यते एव। अतएव रागद्वेषमोहाः दोषा एव। तेषां परिगणनं परिहारस्तु करणीयः। मिथ्याज्ञानापाये यदा मिथ्याज्ञानम् अपयाति तदा दोषाः अपयन्ति। दोषाः यदा अपयन्ति तदा प्रवृत्तिरपि अपयाति। पापात्मिका प्रवृत्तिः, शुभात्मिका च प्रवृत्तिः, उभयविधापि प्रवृत्तिः अपयाति। सामान्यतः पापात्मिका प्रवृत्तिरेव प्रथमम् अपयाति, अनन्तरं क्रमेण अत्रैव पश्यामि गीतायां यः निष्काम कर्मयोगः उपदिष्टः तस्यापि अत्र योगः करणीयः भवति। यतोहि उभयविधानामपि कर्मणां, पापात्मकानां शुभात्मकानां पुण्यात्मकानां कर्मणाम् उभयविधानामपि कर्मणां फलं तु लप्स्यते। यदि फलं लप्स्यते तर्हि तेषां कर्मणां भोगः करणीयः। भोगार्थं भोगायतनम् अपेक्षितं। भोगायतं नाम शरीरम्। शरीरम् अपेक्षितं चेत् तर्हि प्रेत्यभावस्य परम्परा तु चरिष्यत्येव। मरणानन्तरं पुनः जन्म भविष्यति तेषां शुभानां कर्मणां भोगाय। अतएव प्रवृत्तेः विनाशः करणीयः। सः विनाशः कदा भवति? यदा रागः अपयाति। रागः अपयाति, शुभानि यानि कर्माणि सन्ति तेषां कर्माणामपि यानि फलानि भवन्ति तेषां फलानां विषयेपि रागः अपयाति। कुतः अपयाति? एवं परिज्ञाय यत् सर्वमपि सुखं दुःखान्वितं।
संसारे यत्किंचित् सुखम् अनुभूयते तत्सर्वमपि सुखं दुःखेन अनुविद्धं विद्यते। एवं न संभवति यत् सुखं तु स्यात् दुःखस्य संपूर्णतया परिवर्जनं भवेत्। अतएव सुखं प्रति यः रागः विद्यते सः रागोऽपि वस्तुतः शनैः शनैः क्रमशः परिहीनो भवति। एवं दोषापाये प्रवृत्तिः अपयाति, शुभात्मिका अशुभात्मिका च उभयविधापि प्रवृत्तिः अपयाति, विनष्टा भवति। प्रथमम् अशुभात्मिका, अनन्तरं शनैः शनैः क्रमेण ईश्वरार्पणबुद्ध्या क्रियमाणा प्रवृत्तिः। तत्र सा प्रवृत्तिस्तु सर्वथा न अपयाता, परन्तु तस्यां प्रवृत्तौ कारणीभूतः यः रागः आसीत् सः रागः अपगतः। रागे अपगते तु वस्तुतः सा प्रवृत्तिरपि ईश्वरार्पणबुद्ध्या क्रियमाणा, ईश्वरार्पणबुद्ध्या प्रवर्तमाना सती फलजनने समर्था न भवति, सुख दुःख उत्पादने समर्था न भवति। तथा यदि सुख कारणीभूतं पुण्यं नास्ति, दुःख कारणीभूतं पापं नास्ति, तर्हि केषां फलानाम् उपभोगाय जन्म स्यात्? जन्मापि न भवितुमर्हति। जन्म न स्यात्। यदि जन्म न भवति चेत् तर्हि यत् शरीरं लब्धं, यत् जीवनं लब्धं, तस्य जीवनस्य अनन्तरं किमपि अपरं जीवनं नैव लब्धुं शक्यते, नैव प्राप्तुं शक्यते। अतएव अस्य जीवनस्य यदा समाप्तिर्भवति तदनन्तरम् अन्यस्य शरीरस्य प्राप्तिर्न भवति। शरीर प्राप्त्यर्थं कारणीभूतानां सुख दुःखयोः कारणीभूतानां पाप पुण्यानाम् अभावात्। पापमपि नास्ति, पुण्यमपि नास्ति, कस्मात् हेतोः शरीरं स्यात्? यतो हि शरीरं सर्वदा पाप पुण्ययोः फलस्य सुखस्य दुःखस्य वा उपभोगाय भवति। अतः तेषां फलं नास्ति, अस्मात् हेतोः दुःखं न भवितुमर्हति, दुःखस्य कारणं नास्ति, कस्मात् हेतोः दुःखं स्यात्? तर्हि आत्मनः स्वरूपेण अवस्थितिः, आत्मनः स्वरूपेण अवस्थितिः एतादृशः अपवर्गः लब्धः भवति। स एव अपवर्गः अस्य न्यायदर्शनस्य प्रतिपाद्यम् उद्देश्यं प्रयोजनं विद्यते। तर्हि आत्मनः स्वरूपेण अवस्थितिः, तत्स्वरूपं कीदृशं विद्यते? ज्ञानम् आत्मनः आगन्तुको गुणः, दुःखम् आत्मनः आगन्तुको गुणः, सुखम् आत्मनः आगन्तुको गुणः। ये गुणाः आत्मनः विशेषगुणत्वेन प्रतिपादिताः सन्ति ते सर्वेपि गुणाः वस्तुतः आगन्तुकाः गुणाः सन्ति। कारणक्रमेण कारण सामग्री समवधाने सति तेषां गुणानाम् उत्पादः भवति। यथा ज्ञानस्य उत्पाद विषये उच्यते, यदा आत्मा मनसा युज्यते, मन इन्द्रियेण, इन्द्रियम् अर्थेन, तदानीं प्रत्यक्षात्मकं ज्ञानं भवति। परन्तु आत्मनः मनसो योगः, मनसः इन्द्रियेण योगः, एवं तु ज्ञान सामान्यं प्रति आत्ममनसो योगः सामान्य कारणत्वेन प्रतिपाद्यते। परन्तु आत्ममनसो योगरूप सामान्य कारणे सद्भावेपि विशेषाणां कारणानां समग्रतः अभावात् अपवर्गावस्थायां ज्ञानं नोत्पद्यते, किं वा सुखं नोत्पद्यते, दुःखमपि नोत्पद्यते। अतएव आत्यन्तिक दुःख निवृत्तिः अपवर्गः
इति प्रतिपाद्यते। आत्यन्तिक दुःख निवृत्तिर्नाम यस्य दुःख निवृत्तेः अनन्तरं पुनः दुःखस्य उत्पादो न भवेत्। अस्माकं जीवने यद्यपि विभिन्नेषु कालेषु दुःखस्य निवृत्तिः भवति, परन्तु तासां दुःखनिवृत्तीनां भिन्न भिन्न कालेषु उत्पन्नानाम् आत्यन्तिकत्वं नास्ति। यतोहि दुःखनिवृत्तेः किञ्चित् कालानन्तरं पुनः अपरस्यापि दुःखस्य उत्पत्तिर्भवति। अतएव आत्यन्तिक दुःखनिवृत्तिः रूपः परमपुरुषार्थः अपवर्गः सः तदानीमेव लब्धुं शक्यते, तदानीमेव प्राप्तुं शक्यते यदा एतेषां तत्त्वानां ज्ञानं स्यात्। तर्हि एवं तु अस्य दर्शनस्य प्रयोजनं प्रतिपादितम्, उद्देश्यं प्रतिपादितं। संक्षेपेण इदानीम् अस्य ग्रन्थस्य सूत्राणां यः क्रमः, येषां विषयाणां प्रतिपादनं कृतम् अस्ति, प्रथमे सूत्रे येषां तत्त्वानां परिगणनं कृतमस्ति तेषां तत्त्वानां तथा परिगणनस्य का आवश्यकता, किमर्थं तेषां तथा वर्गीकरणं कृतमस्ति, अत्रापि किञ्चित् विचारणीयं विद्यते प्राथमिकरूपेण। तत्र प्रमाण प्रमेय अनया रीत्या तत्त्वानां परिगणनं प्रारब्धम्। प्रमाण प्रमेय संशय प्रयोजन इति रीत्या प्रथमं प्रमाणम् अनन्तरं प्रमेयम्। प्रमाणं नाम प्रमायाः करणम्। प्रमायाः यत् करणं भवति तत् प्रमाणम् उच्यते। किं तावत् प्रमेयं? प्रमायाः यद् विषयं तत् प्रमेयं भवति। तर्हि न्याय सिद्धान्तानुसारेण यत् किमपि विद्यते तत् सर्वमपि प्रमेयम्। यतोहि एतेषां सर्वेषां तत्त्वानां ज्ञानम् अपेक्षितं, तत्त्वज्ञानम् अपेक्षितं। तत्त्वज्ञानं नाम परमात्मकं ज्ञानमेव। तर्हि तत्त्वज्ञान विषयता एतेषां षोडशानामपि तत्त्वानां भवति। अतएव प्रमाणानामपि प्रमेयता भवति। प्रमेयाणां प्रमेयता तु विद्यते एव। संशय प्रयोजन दृष्टांत सिद्धांत अवयव तर्क निर्णय वाद जल्प वितंड हेत्वाभास छल जाति निग्रह स्थानानामपि प्रमेयता विद्यते। यदि एवं सर्वेषामपि प्रमेयता, तर्हि किमर्थम् एतेषां सर्वेषाम् अतिरिक्तरूपेण परिगणनं कृतम्? का विद्यते आवश्यकता? अत्र प्रथमे सूत्रे एव यदा वात्स्यायनः व्याख्याति तदा विवेचयति किमर्थम् एतेषां भिन्नानां विषयाणां तत्त्वानां परिगणनं कृतम्। एतेषां प्रमेयता यद्यपि समाना विद्यते तदानीमपि। प्रथमं प्रमाणानां प्रथमं परिगणनम् अस्मात् कारणात् क्रियते, यतोहि कस्यापि तत्त्वस्य परमात्मकं ज्ञानं प्रमाणाधारितमेव भवति। अतएव प्रमाणानां प्राधान्यवशात् अत्र प्रमाणस्य परिगणनम्। अनन्तरं प्रमेयाणां, केषां प्रमेयाणां? केवलं 12 प्रमेयाणां। यद्यपि अन्येषामपि प्रमेयता विद्यते, केवलम् इमानि 12 एव प्रमेयाणि सन्ति एवं न, परन्तु एतेषां 12 प्रमेयाणां परिगणनस्य औचित्यम् एवमेव विद्यते यत् एतेषां मिथ्याज्ञानं बन्धाय भवति, तत्त्वज्ञानं तु अपवर्गाय जायते। अतएव प्राधान्यवशात् एतेषाम् अत्र परिगणनम्। अनन्तरं तु संशयः परिगणितः। किमर्थं संशयः परिगणितः? यतोहि यः कश्चन अपि
विवादः भवति, यत् किञ्चिदपि अन्वेषणं भवति तस्य अन्वेषणस्य मूले कश्चन सन्देहः भवति। अतः एव संशयः अत्र परिगणितः। पुनश्च प्रयोजनं प्रतिपादितम्। विना प्रयोजनम् अविज्ञाय न मन्दोऽपि प्रवर्तते इति सूक्तिः। यदि प्रयोजनं न प्रतिपादितं तदा कश्चन मूर्खोऽपि तस्य अर्थस्य विषये प्रवृत्तो न भवति। अतः एव तत्र प्रयोजनं। दृष्टान्तः, अनन्तरं दृष्टान्तः परिगणितः। किमर्थं दृष्टान्तः? दृष्टान्तस्य विषये उच्यते यत्र लौकिकपरीक्षकाणां बुद्धिसाम्यं स दृष्टान्तः। लौकिकस्य परीक्षकस्य च यस्मिन् अर्थे यस्मिन् विषये समाना बुद्धिः भवति, समानं ज्ञानं भवति, स दृष्टान्तः भवति। यतोहि दृष्टान्तम् आधारीकृत्यैव विवेचनं कर्तुं शक्यते। विना दृष्टान्तं कश्चन निष्कर्षः प्राप्तुं न शक्यते, विचारयितुं न शक्यते। अत एव दृष्टान्तस्य परिगणनं। सिद्धान्तस्य परिगणनम् अनन्तरं कृतम्। कुतः सिद्धान्तः? सिद्धान्तस्य वस्तुतः सिद्धः अन्तः सिद्धान्तः इति उच्यते। यः अर्थः स्वीकृतः अस्ति सः सिद्धान्तः इति उच्यते। तस्य सिद्धान्तस्य चतुर्धा विभागः ग्रन्थेऽस्मिन् कृतः विद्यते। कश्चन सिद्धान्तः सर्वैः स्वीक्रियते, कश्चन सिद्धान्तः केनचित् स्वीक्रियते, कश्चन सिद्धान्तः केवलं विचारणाय स्वीक्रियते। अनया रीत्या तत्र सिद्धान्तानां चातुर्विध्यं तत्र प्रतिपादितम्। अनन्तरं तर्कः। प्रमाण प्रमेय दृष्टान्त सिद्धांत अवयव। सिद्धान्तानन्तरम् अवयवः किमर्थम्? परं प्रतिबोधयितुम् अवयववाक्यानि प्रयुज्यन्ते। प्रतिज्ञा हेतु उदाहरण उपनय निगमनानि पञ्चवाक्यानि प्रयुज्यन्ते। तानि पञ्चवाक्यानि अवयवपदेन प्रतिपादितानि भवन्ति। अवयवानां योगः अस्मात् हेतोः भवति। अहं कया पद्धत्या अनुमिनोमि, परोपि यः बोद्धः ज्ञान साधनस्य प्रयोगः क्रियते। ज्ञान साधनं ज्ञानं प्रति यत् कारणं भवति तत् कारणम् अन्यस्मिन् व्यक्तौ व्यवस्थाप्यते। यथा अनुमानं प्रति परामर्शः कारणं भवति। यदा अवयववाक्यानि प्रयुक्तानि तदानीं यः श्रोता विद्यते तस्यात्मनि परामर्शः उत्पन्नः भवति। परामर्शाच्च अनुमित्यात्मकं ज्ञानं तस्य जायते। अतः एव अवयवः। वाद निर्णय न संगृहीतः, परन्तु प्रमाणानाम् अनुग्राहकः भवति। किं कारणम् अनुग्राहकः? यदा हि भिन्नानि प्रमाणानि विरोधेन समुपस्थितानि सन्ति एकस्मिन् विषये, तदा तर्कः एकम् अर्थम् अनुगृह्णाति अपरस्य विरोधेन। एकेन प्रमाणेन यः अर्थः प्रतिपाद्यते तत्र विरोधम् उपदर्शयता तर्केण अपरं प्रमाणम् अनुगृहीतं भवति। एष एव तर्कस्य उपयोगः। तर्कानन्तरं तु निर्णयः। एवं संशयात् आरभ्य निर्णयपर्यन्तं
एका प्रक्रिया प्रतिपादिता। यः अर्थः ज्ञातः नास्ति, तम अर्थं ज्ञातुं कया रीत्या प्रयासः कर्तव्यः इति अत्र प्रतिपादितम्। अन्वेषणस्य का प्रक्रिया स्यात् एतत् अत्र प्रतिपादितम्। अतएव उच्यते विमृश्य पक्ष प्रतिपक्षाभ्याम् अर्थावधारणं निर्णयः। विमृश्य संदेहं निधाय पक्ष प्रतिपक्षोपस्थापन द्वारा विपक्षोपस्थापन द्वारा यह अर्थस्य अवधारणं क्रियते तदवधारणं निर्णय इति उच्यते। तर्हि केन क्रमेण अर्थावधारणं कर्तुं शक्यते? यदा संदेहः अस्ति तदानीं दृष्टान्तमुखेन पुनश्च सिद्धान्तानाम् अभ्युपगम सिद्धान्तस्य विशेष अभ्युपगम सिद्धान्त रूपेण किमपि तत्त्वम् उपस्थाप्य तदर्थं विचार्य पंचावयव वाक्यानां प्रयोगं विधाय तर्क प्रयोग द्वारा एकस्य पक्षस्य खण्डनं विधाय निर्णयः करणीयः। एवं रीत्या प्रमाणात् आरभ्य निर्णय पर्यन्तं वस्तुतः स्वयं कया पद्धत्या ज्ञानं प्राप्तुं शक्यते इति प्रतिपादितम्। अनन्तरं तु वादात् आरभ्य वादजल्प वितण्ड हेत्वाभास छल जाति निग्रह स्थानानां वादे विमृश्य पक्ष प्रतिपक्षाभ्यां पक्ष प्रतिपक्ष परिग्रहः भवति। तत्र ज्ञानार्थं निर्णयार्थम् अस्मिन् पक्षे किं भवितुमर्हति, अस्मिन् पक्षे विपरीतौ पक्षौ उपस्थाप्यते। तत्र विचारः भवति किं करणीयं, किम् अस्य तात्पर्यं, कया रीत्या एतत् विचारणीयं, कः पक्षः सम्भवति इति विचार्यते इति वादः। पुनश्च जल्पे किमपि अन्यदपि भवति। जल्पे केषाञ्चन जात्युत्तराणामपि प्रयोगः भवति। केवलं प्रमाणानामेव प्रयोगो न भवति, अपि तु जात्युत्तराणाम् असदुत्तराणामपि प्रयोगः भवति। पुनश्च वितण्डा भवति एका कथा, यत्र केवलं परपक्षस्य खण्डनमेव क्रियते, स्वकीयस्य पक्षस्य उपस्थापनं न क्रियते, सा भवति वितण्डा। हेत्वाभासस्तावत् यत् हेतुना अनुमातुं शक्यते, परन्तु हेत्वाभासेन न अनुमातुं शक्यते। हेतुवत् यः प्रतिभाति स हेत्वाभासः। वस्तुतः स हेतुर्नास्ति, परन्तु हेतुवत् प्रतीयते, हेतुरूपेण समुपस्थापितः स हेत्वाभासः। छल इत्यपि उत्तरं भवति। भिन्नया पद्धत्या हेत्वाभासः हेतुवत् आभासन्ते इति हेत्वाभासः। वस्तुतस्ते हेतवः न सन्ति, परन्तु हेतुरूपेण ते प्रतीयन्ते। अर्थात् तेषां दर्शनेन किमपि कस्यचन अन्यस्य अनुमानं कर्तुं न शक्यते, किमपि अन्यत् अनुमातुं न शक्यते। यदि अनुमीयते चेत् तर्हि तदनुमानं सम्यक् नास्ति, सदनुमानं न भवति। अत एव ते हेत्वाभासः इति प्रोच्यन्ते। यथा कश्चन जलं दृष्ट्वा अग्निम् अनुमातुं वाञ्छति चेत् तर्हि जलं हेत्वाभासः। किं वा अग्निं दृष्ट्वा धूमम् अनुमातुम् इच्छति चेत् तर्हि अग्निः हेत्वाभासः। परन्तु यदा धूमं दृष्ट्वा अग्नेः अनुमानं कर्तुम् इच्छति स न हेत्वाभासो। छलं नाम अर्थविकल्पोपपत्त्या वचनविघातः यदा क्रियते। केनचित् अन्येन अभिप्रायेण वचनम् उक्तमस्ति, परन्तु तस्य वचनस्य अन्यम् अभिप्रायं गृहीत्वा
यदा परपक्षखण्डनं विधीयते तदुच्यते छलम्। यदा कश्चन देवदत्तः नवीनं कम्बलं धारयति, कश्चन वदति नवकम्बलोऽयं देवदत्तः, अपरश्च कथयति किं भोः अयं तु अत्यन्तं निर्धनः, कुतोऽस्य नवकम्बलानि भवितुमर्हन्ति। तर्हि अनया रीत्या प्रथमनवपदस्य अर्थः आसीत् नवीनः, नवीनकम्बलवान् देवदत्तः इति अर्थं बोधयितुं प्रथमेन वाक्यं प्रयुक्तमासीत्। श्रोत्रा तु नवसङ्ख्याककम्बलवान् अयं कथं भवितुमर्हति इति रीत्या छलेन प्रश्नस्य समाधानं क्रियते, खण्डनं क्रियते इति छलम्। पुनश्च जातिः, जात्युत्तराणि सन्ति। यथा कश्चन अनुमिनोति शब्दः अनित्यः कार्यत्वात् घटवत्, अपरः वदति भो यदि कार्यत्वसाधर्म्यात् शब्दः अनित्यः इति भवान् वदति, तर्हि आकाशस्य पदार्थत्वेन साधर्म्यात् शब्दः नित्यः कथं न स्यात्? शब्दोऽपि पदार्थः, आकाशमपि पदार्थम्। तर्हि पदार्थत्वसाधर्म्यात् कुतोऽस्य नित्यता न स्यात्? तर्हि अनया रीत्या एवं यत् समाधानं प्रस्तुतम्, एवं यदुत्तरं प्रस्तुतं तत् जात्युत्तरं विद्यते। किमपि आधारं, कश्चन आधारः तत्र नास्ति, अतएव अनया रीत्या अनुमातुं न शक्यते। विभिन्नानि जात्युत्तराणि सन्ति, 24 संख्याकानि, तत्र इदानीं न विवेच्यन्ते। निग्रहस्थानं तावत् पराजयस्य स्थानं। वादः यदा प्रचलति, एकेन उक्तं शब्दः नित्यः, अपरेण प्रयुक्तं शब्दः अनित्यः, यदा युक्तिः समुपस्थापिता तदा प्रथमा वदति स्वकीयं पक्षम् आधारीकृत्य भोः मया कथम् एवम् उक्तमासीत् यत् शब्दः नित्यः। यद्यपि प्रथमं तेन शब्दस्य नित्यत्व साधनाय प्रतिज्ञा कृता आसीत्, परन्तु अनन्तरं तेन एवं प्रोक्तं यत् कुतोऽस्य शब्दस्य नित्यता, मया तु न एवम् उक्तं शब्दः नित्यः इति। तर्हि सः प्रतिज्ञां त्यजति इति प्रतिज्ञाहानिः, अत एव पराजितः भवति निग्रहस्थानमिति। एतेषु 16 तत्त्वेषु छलजाति हेत्वाभास छलजाति निग्रहस्थानानां परिगणनं कृतमस्ति। एतेषां तत्त्वज्ञानं कया प्रक्रियया निःश्रेयसाधिगमाय उपयुक्तं भवितुमर्हति इति प्रश्नः जागर्ति। यतोहि एवं तु न प्रतिभाति एतेषां तत्त्वज्ञानेन निःश्रेयसा भवितुमर्हति। अतएव वस्तुतः एतेषाम् उपयोगः एवं प्रतिपाद्यते। यथा वृक्षस्य रक्षणाय कण्टकाः निर्मीयते तस्य पार्श्वे, तथैव तत्त्वज्ञानस्य परिरक्षणाय एतेषाम् उपयोगः विद्यते। एतेषाम् उपयोगः करणीयः तत्त्वज्ञानस्य परिरक्षणाय। एवं चिन्तनीयं यत् प्रतिपक्षिणा यदनुमानं प्रयुक्तं, या युक्तिः प्रदर्शिता, सा युक्तिः किं वस्तुतः सदुक्तिः विद्यते, किं सा असदुक्तिर्नास्ति, किम् एतत् जात्युत्तरं नास्ति, किं वा छलोत्तरं नास्ति, एवं सर्वम् अवगन्तव्यं, विचारणीयं। ज्ञायते चेत् तर्हि स्वकीयं यज्ज्ञानं भवति, तस्मिन् ज्ञाने विश्वासः भवति। तस्मात् तत्त्वज्ञानाच्च निःश्रेयसस्य अधिगमः भवति, भवितुमर्हति। एतदेव प्रमुखतया अस्य ग्रन्थस्य प्रतिपाद्यं विद्यते। वेदान्तविषयेभ्यः भवद्भ्यः एताकालेन प्राचीनन्यायशास्त्रम् अधिकृत्य तत्र च षोडशपदार्थविवरणं बहु सम्यक् निरूपणार्थं
वयं भवतां धन्यवादान् समर्पयामः। अत्र भवद्भिः यद्यपि सम्यक् स्पष्टतया सर्वं विवृतं, तदा तदा मयापि तत्र किमपि बिन्दूनि तत्र लिखितानि। एकस्थलेषु प्रायः किञ्चिदेव प्रष्टुमिच्छा आसीत्, केवलं स्पष्टत्वाय भवन्तः तत्र किञ्चिदेव विशदीकुर्वन्तु। सूत्राणाम् अध्यायरूपेण आह्निकरूपेण विभागस्तु यः कृतोऽस्ति, तत्र भवद्भिः सम्यक् एतत् पूर्वं निरूपितम्। एककर्तृकं वा द्विकर्तृकं वा इति मतभेदं सम्यक् उपवर्ण्य अनन्तरं तत्र सिद्धान्तः भवति वर्णितः। आह्निकशब्दस्य कोऽपि विशिष्टः प्रयोगविशेषः अस्ति वा? आह्निकं नाम अन्यभावम् आह्निकम् इति सामान्येन उच्यते किल। अहं नाम दिनमेव वा अथवा 24 वा? अध्यायस्य आह्निकत्वेन व्याकरणेपि एवं दृश्यते, महाभाष्येपि एवम् अस्ति। प्रत्यहम् एवं किञ्चित् उक्तम् इत्यस्ति वा इति किञ्चित् ज्ञातुमिष्यते। पञ्चरात्रम् इत्यादि शास्त्रेषु एवं पञ्चसरात्रेषु उक्तम् इति किमपि तथा विद्यते। तथा अस्य शास्त्रस्य निर्माणे एतत् किमपि हेतुं प्रदर्शयति वा? यथा अहं चिन्तयामि द्विधा भवितुमर्हति। यतोहि तत्र किमपि साक्ष्यं तु अस्माकं पुरस्तात् नास्ति। एका विधा तु एवं भवितुमर्हति यत् शास्त्रकारेण यदा ग्रन्थस्य निर्माणं कृतं तदा एकस्मिन् दिने यद् यत् प्रतिपादितं तत् आह्निकपदवाच्यं भवति। एकस्मिन् आहनि यावत् पर्यन्तं प्रतिपादितं। द्वितीयम् एवं भवितुमर्हति। अनया रीत्या यद् वर्गीकरणं विद्यते सर्वथा तद्वर्गीकरणं वैज्ञानिकम् अस्ति। एकस्मिन् आहनि येषां विषयाणां प्रतिपादनं कृतम्, अपरे आहनि येषां विषयाणां प्रतिपादनं कृतं, ते विषयाः परस्परम् अत्यन्तं समग्रतया एवं यथा इदानीम् आधुनिककाले यथा लेक्चर् भवति, एकस्मिन् व्याख्याने सम्बद्धाः विषयाः प्रतिपादिताः भवन्ति, तथैव तत्रापि एकस्मिन् आह्निके ये ये विषयाः प्रतिपादिताः तेषाम् अत्यन्तं सम्बन्धः विद्यते। अपरे आहनि ये विषयाः प्रतिपादिताः, द्वितीये आह्निके ये विषयाः आगताः, तेष्वपि विषयेषु परस्परम् अत्यन्तं घनिष्ठः सम्बन्धः भवति। एका प्रक्रिया तु एवं भवितुमर्हति। अब यत् अनया रीत्या तैः लिखितं भवेत्, 10 दिनेषु एतत् निर्मितम् इति भवति। पञ्चाध्यायेषु भवितुमर्हति, किन्तु अहं यथा चिन्तयामि अपरा सम्भावना अधिकं मम मनसि आयाति। यतोहि सूत्ररूपेण प्रतिपादितमस्ति। तर्हि एकस्मिन् आहनि येषां विषयाणां पाठनं कृतं ते विषयाः एकस्मिन् आह्निके परिगणिताः। यतोहि अत्र कारणमेवं प्रतिभाति। एकेन समग्रं न्यायसूत्रं लिखितम् इति तु मया प्रतिपादितं, परन्तु तत्र एवं न वक्तुमिच्छामि अहं यत् सर्वथा नवीनम् एतत् न्यायसूत्रम् अक्षपादेन गौतमेन प्रतिपादितं। यतोहि तत्र कारणम् इदं चरकसंहितायाम् अनेकत्र न्यायसूत्रस्य विविधाः विषयाः परिगणिताः सन्ति, प्रतिपादिताः सन्ति सम्यक् रीत्या, किञ्चित् परिवर्तनेन, किञ्चित् व्यत्यासेन। पुनश्च अस्माकं यादृशी प्रक्रिया विद्यते, लिखितस्य प्रक्रिया अस्माकं नासीत्। अस्माकं प्रक्रिया कर्णपरम्परैव संरक्षणस्य आसीत्, श्रुतपरम्परा आसीत्। तर्हि यथा तत्रापि कश्चन आह अनिमित्यतो भावोत्पत्तिः एवं रीत्या। पुनश्च यदा अहं व्यचार्यं वैदल्यसूत्रस्य न्यायसूत्रस्य अन्तः सम्बन्धविषये, तस्मिन् विषये एकः आलेखो मया लिखितः आसीत्। एवं प्रतिभाति
यत् अनेकत्र वैदर्भ्यसूत्रे यानि खण्डनानि सन्ति तेषां खण्डनानाम् आभासः परीक्षाप्रकरणे यानि सूत्राणि सन्ति तत्र आयाति। अतः मम एषः निष्कर्षः अस्ति यत् पूर्वशः प्राक्कालतः एव नागार्जुनस्य पुनश्च न्यायसूत्रकृतः कर्तुः अक्षपादस्य प्राक्कालेपि चर्चायाम् एतानि सूत्राणि आसन्। अत एव जयन्तभट्टेन एकत्र प्रोच्यते आदिसर्गात् प्रभृति वेदवदिमहाविद्याः प्रवृत्त्याः संक्षेपविस्तरविवक्षया तु तास्तां कर्तॄन् आचक्षते। तर्हि एवं मम अभिमतं प्रतिभाति यत् एकस्मिन् दिने यावान् पाठः तैः पाठितः स पाठः आह्निकपदभावः अस्ति। अन्यदेकं प्रष्टव्यं सूत्रशैलीविषये सूत्राणां ग्रथनं यथा अस्ति विषयविभागार्थं यथा ग्रथनं भवति तत्र यदि अधिकरणशैली इति किञ्चित् वयं वदामः न्यायसूत्रेषु अधिकरणं भवति किल प्रत्यान्यम् अस्ति वा न वा इत्येकं यथा इदानीं मीमांसायां तु विद्यते अधिकरणरूपत्वं व्याकरणे प्रायः प्रकरणत्वेन उच्यते। एवम् अस्मिन् शास्त्रे किमपि विशिष्टं प्रकारम् आधृत्य सूत्राणि प्रणीतानि सन्ति वा यद्वा यत्र इदानीं पञ्चाङ्गम् अधिकरणं दशाङ्गम् अधिकरणम् इत्यादि भवति तादृशमत्र तादृशी काचित् विशिष्टा रीतिः न्यायसूत्रेषु विद्यते। अधिकरणरीत्या संरचनात्मकदृष्ट्या पृच्छामि। अधिकरणात्मकरूपेण तु अत्र नास्ति, अधिकरणविधेया तु अस्ति नास्ति अस्मिन् ग्रन्थे, परन्तु तदेव विद्यते सा एव प्रक्रिया अत्र षोडशपदार्थानाम् उद्देशः कृतः लक्षणं कृतं अवश्य परीक्षा विधीयते एकैके प्रश्नानि समुपस्थाप्य अनया रीत्या। अनन्तरम् अन्यदेकं प्रष्टव्यं मिथ्याज्ञानस्य सर्वस्यापि न दोषावहत्वम् इति भवद्भिः उक्तं। मिथ्याज्ञानानां सर्वेषां मया तथा श्रुतं तथैव वा इति पूर्वं तत्र सन्देहस्तु विद्यते सर्वेषामपि मिथ्याज्ञानानां दोषावहत्वम् अस्ति न वा इति। केषाञ्चन विषये एव मिथ्याज्ञानं न युज्यते इति उक्तमिव अहम् अशृणवम्। तथा अस्ति वा नो चेत् मया सम्यक् न गृह्यते चेत् मया एवम् उक्तमासीत् एतेषां 12 तत्त्वानां विषये यत् मिथ्याज्ञानं भवति तत् साक्षात् बन्धनकारी भवति। अन्येषां विषयेपि यत् मिथ्याज्ञानं भवति तदपि बन्धनकारी भवितुमर्हति किन्तु न साक्षात् किन्तु परम्परया। अपि तु तत् दोषावहत्वं नाम बन्धनहेतुत्वं। बन्धनहेतुत्वं सर्वत्र साक्षात् परम्परया वा विद्यते कुत्रापि अस्ति मिथ्याज्ञानं तु हेयमेव तत् स्वीक्रियते। परन्तु यदि तथा उक्तमस्ति तर्हि एवं साक्षात् बन्धनकारित्वं कुत्र एतद् मनसि निधाय समीचीनं केवलं तत् अनन्तरम् अपवर्गविषये केवलम् एकं प्रष्टव्यं नैयायिकैस्तु शब्दस्य प्रामाण्यम् अङ्गीक्रियते भवतः नाम अपौरुषेयत्वेन नो चेदपि ईश्वरत्वात् प्रमाणत्वेनापि इति स्वीक्रियते स स्वराट् भवति इत्यादि तत्र पर्येति जक्षत्क्रीडनरोमाणः स्त्रीगर्भायानैर्वा इत्यादि उपनिषत्सु विद्यते। कुत्रापि सुखस्य सम्बन्धः एव नास्ति दुःखस्य नास्ति इति तु स्पष्टमुक्तं कण्ठरवेण उक्तमस्ति सुखस्यापि स्पर्शः एव नास्ति इति प्रतिपादितं यतः तस्यापि अनित्यत्वं